श्री वेंकटेश श्री श्रीशेषशैलसुनिकेतनदिव्यमूर्ते नारायणाच्युतहरेणिनायताक्ष लीलाकटाक्षपरिरक्षितसर्वलोक श्री मम देहि करावलम्बम् ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणे श्रीमत्सुदर्शनसुशोभितदिव्यहस्त कारुण्यसागरशरण्यसुपुण्यमूर्ते श्रीवेङ्कटेशम देहि करावलम्बम् वेदान्तवेद्य श्रीपद्मनाभकमलार्चितपादपद्मा श्रीवेङ्कटेशम देहि करावलम्बम् लक्ष्मीपते निगमलक्ष निजस्वरूपा कामादिदोषपरिहारितबोधदायिन् दैत्यादिमर्दन जनार्दन वासुदेव श्रीवेङ्कटेशम देहि करावलम्बम् तापत्रयं हर संरक्ष मां करुणया सरसीरुहाक्ष मच्छिष्यमप्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेशम देहि करावलम्बम् श्रीजातरूपनवरत्नलसत्किरीट कस्तूरिकातिलकशोभिललाटदेश राकेन्दुबिम्बवदनाम्बुजवारिजाक्ष श्रीवेङ्कटेश मम देहि करावलम्बम् वन्दारुलोकवरदानवचोविलास रत्नाढ्यहारपरिशोभितकम्बुकण्ठ केयूररत्नसुविभासि दिगन्तराळ श्रीवेङ्कटेश मम देहि करावलम्बम् दिव्याङ्गदाञ्चितभुजद्वयमङ्गलात्मन् केयूरभूषणसुशोभितदीर्घबाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेशम देहि करावलम्बम् स्वामीम् जगद्धरणवारिधिमध्यमग्नम् मामुद्धराव्यकृपया करुणापयोदे लक्ष्मीम् च देहि मम, दे। मम धर्मसमृद्धिहेतुम् श्रीवेङ्कटेशम देहि करावलम्बं दिव्याङ्गरागपरिचर्चितकोमलाङ्ग पीताम्बरावृतततनूतरुणार्कदीप्ते सत्काञ्चनाभपरिधानसुपट्टबन्ध श्रीवेङ्कटेश मम देहि करावलम्बं रत्नाढ्यधाम सुनिबद्धकटिप्रदेश माणिक्यदर्पणसुसन्निभजानुदेश जङ्घाध्वयेन परिमोहित सर्वलोक श्रीवेङ्कटेशमम देहि करावलम्बम् लोकैकपावनसरित्परिशोभिताङ्ग्रे त्वत्पाददर्शन दिनेशमहाप्रसादात् हार्दम् तमश्च सकलम् लय मम देहि करावलम्बम् कामादिवैरिनिवहोच्छुतमे प्रयात दारिद्र्यमप्यपगतम् सकलम् दयालो दीनञ्च मां समवलोक्य दयाद्रदृष्ट्या मम देहि करावलम्बम् श्रीवेङ्कटेशपदपङ्कज षट्पदेन श्रीमन्नृसिंहयतिना रचितम् जगत्याम् ये मनुजा पुरुषोत्तमस्य ते प्राप्नुवन्ति परमां पदवीं मुरारे इति श्री श्री श्रीशृङ्गेरीजगद्गुरुणा श्रीनृसिंहभारतीस्वामिना रचितश्रीवेङ्कटेशकरावलम्बस्तोत्रम्